श्री महामृत्युंजय कवचम श्री भैरव उवाच शृणुस्व परमेशानि कवचम मन्मुखोदितं महामृत्युंजयाख्यस्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युंजय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युंजय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चन्द्रमण्डलमध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रू वो सदा शिवः नीलकण्ठोऽवता नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो नासामे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्दौ स्कन्दपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः पायादङ्गलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादौ मृत्युञ्जयो वतु पादादिमूर्ध्पर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः
पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य माम् रणे राजकुले द्यूते विषमे प्राणसंशये पायादोङ्जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतम् यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चन्द्रमण्डल मध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रूवो सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो नासामे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्दो स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गलिसंयुतान् स्तनोतारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्ध्वपर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः
पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोङ् महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतम् यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चन्द्रमण्डल मध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रू वो सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो नासा मे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्दौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गलिसंयुतान् स्तनोतारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादौ मृत्युञ्जयोऽवतु
पादादिमूर्धपर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोङ् महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चन्द्रमण्डलमध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रू सदा शिवः नीलकण्ठोऽवता नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो नासा मे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्दौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्वौ मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु
शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयो वतु पादादिमूर्ध्पर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोङ्जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतम् यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं होमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चंद्रमंडल मध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रू वो सदा शिवः नीलकण्ठोऽवता नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो नासा मे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्दो स्कन्दपिता पातु हस्तौ मे गिरिशो वतु
नखान में गिरिजानाथः पायादंगलि संयुतान स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्व मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयो वतु पादादिमूर्ध्पर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोङ्जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। श्रीभैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयाख्यस्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरि तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य भैरव ऋषिः गायत्री छन्दः मृत्युञ्जय रुद्रो महादेवो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं व चतुर्वर्ग साधने विनियोगः चंद्रमंडल मध्यस्थे रुद्रभारे विचिन्त्यते तत्रस्थं चिन्तयेत् साध्यं मृत्युमाप्नोऽपि जीवित ॐ जुं सः ह्रौं शिरं पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं च ॐ ह्रौं भ्रूवो सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमे बतच्छुति त्रिलोचनोऽवताद्गण्डो
नासा मे त्रिपुरान्तकः मुखं पीयूषघटमदृष्टो मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियो वतु स्कंदो स्कंदपिता पातु हस्तौ मे गिरिशो वतु नखान मे गिरिजानाथः पायादंगलिसंयुतान् स्तनोतारापतिः पातु वक्षः पशुपतिर्मम कुक्षि कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकथातनः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयो वतु पादादिमूर्ध्पर्यन्ताम् अघोरः पातु मां सदा शिरसः पातपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्नां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादोंजुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु।